कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। ॐ नमो भगवते वासुदेवाय। श्रीमद्भागवते दशमस्कन्धे अथ षष्ठितमोऽध्यायः। श्रीशुक उवाच कर्हिचित्सुखमासीनं स्वल्पतस्थं जगद्गुरुं पतिं पर्यचरद्भैष्मी व्यजनेन सखीजनैः यस्त्वेतल्लीलया विश्वं सृजत्यत्यवतीश्वरः स हि जातः स्वसेतूनां गोपीठाय यदुस्वजः तस्मिन्नन्तर्ग्रहे भ्राजन् मुक्तादामविलम्बिना विराजिते वितानेन दीपैर्मणिमयैरपि मल्लिकादामभिपुष्पैर्द्विरेफकुलनादितैः जालरन्ध्रप्रविष्टैश्च गोभिश्चन्द्रमशोमलैः पारिजातवनामोद वायुनोद्यानशालिना धूपैरगुरजैराजन् जालरन्ध्रविनिर्गतैः पयफेननिभे शुभ्रे पर्यङ्के कशपूत्तमे उपतस्ते शुकासीनं जगतामीश्वरं पतिं वालव्यजनमादाय रत्नदण्डं सखीकरात् तेन विजयती देवी उपासांश्चक्र ईश्वरम् सोऽप्याच्युतं क्वणयति मणिनूपुराभ्यां रेजेङ्गुलीयवलय व्यजनाग्रहस्ता वस्त्रान्तगूढकुचकुङ्कुमशोणहार भासानितम्बधृतया च परार्घ्यकाञ्च्या ताम्रूपुणीं श्रियमनन्यगतिं निरीक्ष्य या लीलया धृततनोरनुरूपरूपा प्रीतस्मयन्नलककुण्डलनिष्ककण्ठ वक्त्रोल्लसस्मितशुधां हरिरावभाषे। श्रीभगवान् उवाच राजपुत्रीप्सिता भूपैर्लोकपालविभूतिभिः महानुभावैः श्रीमद्भिः रूपौदार्यबलोर्जितैः तान् प्राप्तान्नर्थितो हित्वा चैद्यादीन् स्मरदुर्मदान् दत्ता भ्रात्रा स्वपित्रा च कस्मान्नो ब्रवशे समान् राजव्यो बिभ्यत शुभ्रो समुद्रं शरणं गतान् बलवद्भिर्कृतद्वेषान् प्रायस्तक्तनपाशनान् अस्पृष्टवर्त्मनां पुंसाम् अलोकपथमीयुषाम् आश्रिता पदवीं शुभ्रुः प्रायशीदन्ति योषितः निष्किञ्चना वयं सस्वन् निष्किञ्चन जनप्रियाः तस्मात् प्रायेण नैयाड्या मां भजन्ति सुमध्यमे ययोरात्मसमं वित्तं जनमैश्वर्याकृतिर्भवः तयोर्विबाहो मैत्री च नोत्तमाधमयो क्वचित् वैदर्भ्येतदविज्ञाय त्वया दीर्घसमीक्षया व्रता वयं गुणैर्हीना भिक्षुभिश्लाघिता मुदा अथात्मनोनुरूपं वै भजस्व क्षर्तियशभं येन त्वामाशिषः सत्या इहामुत्र च लप्स्यसे चैद्य शाल्वजरासन्द दन्तवक्तादयो नृपाः मम द्विषन्ति वामोरु रुक्मी चापि तवाग्रजः तेषां वीर्यमदान्धानां द्रप्तानां स्मयनुत्तये आनिताशमया भद्रे तेजोपहरता शताम् उदासीना वयं नूनं नस्तप्रत्यार्थकामुकाः आत्मलब्धा स्महे पूर्णा गेहयोर्ज्योतिरक्रियाः। श्रीशुक उवाच एतावदुक्त्वा भगवान् आत्मानं वल्लभामिव मन्यमानामविश्लेषात् तदर्पघ्नम् उपामरत् इति त्रिलोकेशपते सदात्मनः प्रियस्य देव्य श्रुतपूर्वमप्रियम् आश्रुत्य भीता हृदि जातवेपथो चिन्तां दुरन्तां रुदती जगामः तदा सुजातेन नखारुणश्रिया भुवं लिखन्त्य शुभिरञ्जनाशितैः आसिञ्चति कुङ्कुमरूषितौ स्तनौ तस्थावधो मुख्यते दुःखरुद्धवाग् तस्यासु दुःखभयशोकविनष्टबुद्धेर्
हस्ताशलद्वलयतो व्यजनं पपात देहश्च विक्लवधिय सहसैव मुह्यन् रम्भेव वायुविहता प्रविकीर्य केशान् तद्दृष्ट्वा भगवान् कृष्णः प्रियाया प्रेमबन्धनं हास्यप्रौढीमजानन्त्याः करुणसोन्मकम्पत पर्यङ्कादवरुय्याशु तामुत्थाप्य चतुर्भुजः केशान् समुह्य तद्वक्त्रं प्रामृजत्पद्मपाणिना प्रमज्याश्रुकले नेत्रे सनौचोपहतौ शुचा आश्लिष्य बहुना राजन् अनन्यविषयां सतीं सान्त्वयामाश तत्सान्त्वज्ञः कृपया कृपणां प्रभुः हास्यप्रौढीभ्रमश्चित्ताम् अतदर्हां सतां गतिः श्रीभगवान् उवाच मामावेदर्व्यसूयेथा जाने त्वां मत्परायणां तद्वचः श्रोतुकामेन फैल्याचरितमङ्गने मुखं च प्रेमसंरम्भ स्फुरिताधरमीक्षितुं कटाक्षे पारुणापाङ्गं सुन्दरभ्रकुटीतटम् अयं हि परमो लाभो ग्रहेषु ग्रहमेधिनां यन्नमैर्नीयते यामः प्रिययाभिरुभामिनि। श्रीशुक उवाच शैवं भगवता राजन् वैधर्वी परिशान्विता ज्ञात्वा तत्परिहासोक्तिं प्रियत्यागभयं जहौ बभाषऋषभं पुंसां वीक्षन्ति भगवन्मुखं सव्रीडहासरुचिरस्निग्धापाङ्गेन भारत। रुक्मिण्योवाच नन्वेवमेतदरविन्दविलोचनाः यद्वै भवान् भगवतो षदशी विभुम्नः क्व स्वे महिम्नभिरतो भगवान्स्रधीश क्वाहं गुणप्रकृतिरज्ञगृहीतपादा सत्यं भयादिव गुणेभ्य उरुक्रमान्तः शेते समुद्र उपलम्भनमात्रात्मा नित्यं करीन्द्रियगणैकृतविग्रहस्त्वं त्वत्सेवकैर्नपपदं विदुतं तमुन्धं त्वत्पादपद्ममकरन्दजुषां मुनीनां वर्त्मा स्फुटं नृपशुभिर्ननु दुर्विभाव्यं यस्मादलौकिकमिवेहितमीश्वरस्य भूमंस्तवेहितमथो अनुये भवन्तं निष्किञ्चनो ननु भवान् न यतोऽस्ति किंचित् यस्मै वलिं वलिभुजोऽपि हरन्तजाद्याः न त्वा विदन्त्यश्रुतपोतकमाड्यतान्धाः प्रेष्टो भवान् बलिभुजामपि ते पितुभ्यम् त्वं वै समस्तपुरुषार्थमयफलात्मा यद्वाञ्छया सुमतयो विसजन्ति कृत्स्नं तेषां विभो समुचितो भवतः समाज पुंसस्त्रियाश्चरतयो सुखदुःखिनोर्नः त्वं न्यस्तदण्डमुनिभिर्गदितानुभाव आत्मात्मदश्च जगतामिति मे व्रतोषि हित्वा भवद्भ्रुव उदीरितकालवेग ध्वस्ताशिशोऽब्जभवनाकपतीन् कुतोऽन्ये जाड्यं वचस्तव गदाग्रजयस्तु भूपान् विद्राव्यशाङ्गनिनदेन जहर्थमां त्वं सिंहो यथा स्वबलिमीशपशून् स्वभागं तेभ्यो भयाय यदुदधिं शरणं प्रपन्नः यद्वाञ्छया नृपशिखामणयोऽङ्गवेन्य जायन्तनाहुषगयादय एकपत्यं राज्यं विसर्ज्य विविशर्वनमम्बुजाक्ष सीदन्ति तेन पदवीं त इहास्थिता किम् कान्यं श्रयेत तव पादसरोजगन्धम् आग्राय सन्मुखरितं जनतापवर्गं लक्ष्म्यालयं त्वविगणय्य गुणालयस्य
मृत्यासदोरुभयमर्थविवेक्तदृष्टिः तं त्वानुरूपमभजं जगतामधीशम् आत्मानमत्र च परत्र च कामपूरं श्यान्मे तवाङ्घ्रिरणं श्रुतिभिर्भ्रमन्त्या यो वै भजन्तमुपयात्यनृतापवर्गः तस्याशुरच्युतनृपा भवतोपदिष्टाः स्त्रीणां ग्रहेषु खरगो स्वविडालवृत्त्याः यत्कर्णमूलमरिकर्षणनोपयायात् युष्मत्कथामृडविरञ्च सभासु गीता त्वक्स्मश्रुरोमनखकेशपिनद्धमन्तम् मासास्तिरक्तकृमिवेट्कफपेत्तवातं जीवच्छवं भजति कान्तमतिर्विमूढा या ते पदाब्जमकरन्दमजिघ्रति स्त्री अस्त्वं भुजाक्षममते चरणानुराग आत्मन्रतस्य मयि चानतिरेक्तदृष्टेः यर्हस्य वृद्धय उपात्तरज्योतिमात्रो मामीक्षसे तदुहन परमानुकम्पा नैवालिकमहं मन्ये वचस्ते मधुसूदन अम्बाया इव हि प्रायः कन्यायाश्चाद्रति क्वचित् व्यूढायाश्चापि पुंशल्या मनोभ्येति नवं नवं बुधोषतिं न बिभ्रेयात् तां बिभ्रदुभयच्युतः श्रीभगवान् उवाच साध्वये त्रिश्रोतुकामैस्त्वं राजपुत्री प्रलम्भिता मयोदितं यदन्वाथ सर्वं तत्सत्यमेव हि यान्यान् कामयसे कामान् मय्यकामाय भामिनी सन्ति एकान्तभक्तायास्तव कल्याणि नित्यदा उपलब्धं पतिप्रेम पातिवृत्यं च ते नघे यद्वाक्यैश्चाल्यमानाय न धीर्मय्यपकर्षिता ये मां भजन्ति दाम्पत्ये तपसा व्रतचर्यया कामात्मनोपवर्गेशं मोहिता मम मायया मां प्राप्य मानिन्यपवर्गसम्पदं वाञ्छन्ति ये सम्पद एव तत्पतिं ते मन्दभाग्या निरयेऽपि ये नृणां मात्रात्मकत्वा निरयः सुसङ्गमः दृष्टाग्रहेष्वर्यशकन्मयी त्वया कृतानुवृत्तिर्भवमोचनी खलैः सुदुष्कराशौ सुतरां दुराशिषो यशुम्भराया नृकतिञ्जुषश्रियाः नत्वादृशिं प्रणयिनीं गृहिणीं ग्रहेषु पश्यामि मानिनीयया स्वविवाहकाले प्राप्तान्नपानवगणैरहो मे प्रस्थापितो द्विज उपश्रुतसत्कथस्य भ्रातुर्विरूपकरणं युधि निर्जितस्य प्रोद्वाहपर्वणि च तद्वदमक्षगोष्ठ्यां दुःखं समुत्थमसहो स्मदयोगभीत्या नैवाब्रवी किमपि तेन वयं जितास्ते दूतस्त्वयात्मलभनेषु विविक्तमन्त्रः प्रस्थापितो मयि चिरायति शून्यमेतत् मत्वा जिहास इदमङ्गमनन्ययोग्यं तिष्ठेत तत्त्वयि वयं प्रतिनन्दयामः। श्रीशुक उवाच एवं सौरतसंलापैर्भगवान् जगदीश्वरः स्वरतो रमया रेमे नरलोकं विडम्बयन् तथान्यासामपि विभुर्ग्रहेषु गृहवानिव आस्थितो गृहमेदीयान् धर्मालोकगुरुर्हरिः। जय जय स्वस्ति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे कृष्णरुक्मिणी संवादो नाम षष्ठितमोऽध्यायः। श्रीबालकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने
प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। श्रीगोविन्दाय नमो नमः।